अथ 43 सर्गः। ततः समीक्ष्य शयने सन्नम् शोकेन पार्थिवम् कौसल्यापुत्र शोकार्ता तमुवाच महीपतिम् राघवेन रशार्दूले विषम् मुक्त्वा हि जिह्मगा विचरिष्यति कैकेयी निर्मुक्तेव हि पन्नगी विवास्य रामम् सुभगा लब्धकामा समाहिता त्रासयिष्यति माम् भूयो दुष्टा हिरिव वेश्मनि अथास्मिन्नगरे रामश्चरन् भैक्षम् गृहे वसेत् कामकारो वरम् दातुमपि दासम् ममात्मजम् पातयित्वा तु कैकेय्या रामम् स्थानाद्यथेष्टतः प्रविद्धो रक्षसाम् भागः पर्वणि वाहिताग्निना नागराजगतिर्वीरो महाबाहुर्धनुर्धरः वनमाविशते नूनम् सभार्यः सह लक्ष्मणः वने त्वदृष्टदुःखानाम् कैकेय्यनुमते त्वया त्यक्तानाम् वनवासाय कान्यावस्था भविष्यति ते रत्नहीरास्तरुणाः फलकाले विवासिताः कथम् वत्स्यन्ति कृपणाः फलमूलैः कृताशनाः अपीदानीम् स कालः स्यान्मम शोकक्षयः शिवः सह भार्यम् सह भ्रात्रा पश्येयमिह राघवम् श्रुत्वैवोपस्थितौ वीरौ कदा योध्या भविष्यति यशस्विनी हृष्टजना सोच्छ्रितध्वजमालिनी कदा प्रेक्ष्य नरव्याघ्रावरण्यात् पुनरागतौ भविष्यति पुरी हृष्टा समुद्र इव पर्वणि कदा योध्याम् महाबाहुः पुरीम् वीरः प्रवेक्ष्यति पुरस्कृत्य रथे सीताम् वृषभो गोवधूमिव कदा प्राणिसहस्राणि राजमार्गे ममात्मजौ लाजैरवकरिष्यन्ति प्रविशन्तावरिन्दमौ प्रविशन्तौ कदा योध्याम् द्रक्ष्यामि शुभकुण्डलौ उदग्रायुधनिस्त्रिंशौ सशृङ्गाविव पर्वतौ कदा सुमनसः कन्या द्विजातीनाम् फलानि च प्रदिशन्त्यः पुरीम् हृष्टाः करिष्यन्ति प्रदक्षिणम् कदा परिणतो बुद्ध्या वयसा चामरप्रभः अभ्युपैष्यति धर्मात्मा सुवर्ष इव लालयन् निःसंशयम् मया मन्ये पुरा वीरकदर्यया पातु कामेषु वत्सेषु मातॄणाम् शातितास्तनाः साहम् गौरिव सिंहेन विवत्सा वत्सला कृता कैकेय्या पुरुषव्याघ्रबालवत्सेव गौर्बलात् न हि तावद्गुणैर्जुष्टम् सर्वशास्त्रविशारदम् एकपुत्रा विना पुत्रमहम् जीवितुमुत्सहे न हि मे जीविते किञ्चित् सामर्थ्यमिह कल्प्यते अपश्यन्त्याः प्रियम् पुत्रम् लक्ष्मणम् च महाबलम् अयम् हि माम् दीपयतेऽद्यवन्यस्तनूजशोकप्रभवो महाहितः महीमिमाम् रश्मिभिरुत्तमप्रभो यथा निदाके भगवान् दिवाकरः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 43 सर्गः।